श्रीरंग वीर रघुपुंगव वीरमौली गुरुवीडतेन्द्र करुणा परिणाम बोधम शेषाचले सुचिर बोधित छात्र बृंदम शेषाद्रिनाथ गुरुवर्यमहं प्रपद्ये यत्पदाम्बोरुहत्यान विध्वस्ता शेषकल्मषः वस्तुतामुपयातोऽहं यामुनेः यं नमामि तम्। नमो नमः। नवमाध्याये तृतीयः श्लोकः अस्माभिः पठनीयः वर्तते। पूर्वं श्लोकद्वयं दृष्टम्। अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तप अप्राप्य मां निवर्तन्ते मृत्यु संसार वर्त्मनि इति तृतीयः श्लोकः। अश्रद्धदानाः पुरुषाः धर्मस्यास्य परन्तप परन्तप यः विरोधिनं नाशयति सः परन्तप इत्युच्यते। अस्य धर्मस्य अश्रद्धदानाः पुरुषाः भक्तियोग विषये येषां तावत् श्रद्धा नास्ति ते अश्रद्धदानाः पुरुषाः। भक्तियोगाख्य उपासने श्रद्धा अपेक्षते सर्वेषां। येषां तावत् श्रद्धा नास्ति ते अश्रद्धदानाः इत्युच्यते। माम् अप्राप्य मृत्यु संसार वर्त्मनि निवर्तन्ते। येषां श्रद्धा नास्ति ते माम् अप्राप्य, ये मां प्राप्नुवन्ति तेषां तावत् क्लेशः एव नास्ति। ये मां न प्राप्नुवन्ति तेषां क्लेशः। कः क्लेशः? मृत्यु संसार वर्त्मनि निवर्तन्ते। मृत्यु संसार वर्त्मनि स्पष्टं विनाशः यदा भवति तदा संसार दशायां पुनः पुनः आवर्तन्ते इत्यर्थः। पुनः पुनः अत्रैव तिष्ठन्ति इत्यर्थः। भाष्यकारस्य पंक्तिं पश्यन्तु। अस्य उपासनाख्यस्य धर्मस्य भक्तियोगः भक्तियोग उपासनम् इत्याख्यस्य धर्मस्य निरतिशय प्रियम् अद्विषयतया स्वयं निरतिशय प्रिय रूपस्य परमनिश्रेयस रूप मत्प्राप्ति साधनस्य अस्य अव्ययस्य उपादान योग्य दशां प्राप्य अश्रद्धदानाः। इदानीं भाष्यकाराः इत्थम् अभिप्रयन्ति। उपासनाख्यस्य धर्मस्य भक्तियोगम् इत्युपासनाख्यस्य धर्मस्य निरतिशय प्रियम् निरतिशय प्रिय मद्विषयतया अत्यन्तं प्रीतिः अपेक्षते। मद्विषये यस्य प्रीतिरस्ति पूर्वमपि प्रतिपादितमासीत् अनसूयवे ते इति। निरतिशय मद्विषयतया स्वयं निरतिशय प्रिय रूपस्य मम विषये अत्यन्तं प्रीतिः वर्तते। मम स्वरूप विषये मम स्वरूपं ज्ञातुं ये प्रभवन्ति तेषामेव मद्विषयक प्रीतिर्भवति। परमनिश्रेयस रूप मत्प्राप्ति साधनस्य अव्ययस्य परमनिश्रेयस रूप मत्प्राप्ति साधनस्य अस्य भक्तियोगस्य उपादान योग्यदशां प्राप्य एतत्तु स्वीकरणे तेषां योग्यता अस्ति। परम् अश्रद्धदानाः
विश्वासपूर्वकत्व रहिताः पुरुषाः यतोहि मम विषये प्रीतिर्नास्ति तेषां मम विषये प्रीत्यभावात् विश्वासः नास्ति भागवते वर्तते यः कथां शृणोति तस्य तावत् प्रथमं विश्वासः अपेक्षते कथा श्रवणे विश्वासः नास्ति चेत् तर्हि कथायां कुतर्कबुद्धिः भवेत् कुतर्कबुद्धिरेव आगच्छति कथायां विश्वासः अपेक्षते कैकेयी 14 वर्षाणि रामं प्रेषितवती वनं प्रति इत्युच्यते अयि भोः कैकेयी किमर्थं प्रेषितवती 14 वर्षाणि यावत् किमर्थं 15 वर्षाणि न प्रेषितवती आसीत् किमर्थं 13 वर्षं न प्रेषितवती दशरथः किमर्थं समीचीनतया भागं कृत्वा न दत्तवान् पायासं तर्हि सुमित्रायाः वारद्वयं किमर्थं कृतं किमर्थं दत्तम् इत्यादयः प्रश्नाः यदि पृच्छ्यन्ते कथाश्रवणे तर्हि कथायाम् इंट्रेस्ट न भवति प्रायः अतः विश्वासः अपेक्षते सर्वास्वपि कथासु पुराण इतिहास कथासु विश्वासः अपेक्षते अतः विश्वासपूर्वकत्वरहिताः पुरुषाः येषां विश्वासः नास्ति भक्ति उपासन मार्गे गन्तुं तेषाम् अधिकारः अस्ति चेदपि अश्रद्धदानाः पुरुषाः ये भवन्ति माम् अप्राप्य मृत्युरूपे संसारवत्मनि नितरां वर्तन्ते इत्यर्थः माम् अप्राप्य मृत्युरूपे संसारे मृत्युरूप संसाराख्य वर्त्मनि सर्वदा अत्रैव तिष्ठन्ति नितरां वर्तन्ते एतत् त्यक्त्वा गन्तुं न शक्नुवन्ति ते तत्रैव तिष्ठन्ति इत्यर्थः अतः महदिदम् आश्चर्यम् इत्यर्थः महदिदम् आश्चर्यं मम स्वरूपविषये ज्ञानाय प्रवर्तयितुं तेषाम् अधिकारः अस्ति चेदपि न प्रवर्तन्ते खलु ते अतः ते अश्रद्धदानाः पुरुषाः ते मां न प्राप्य अत्रैव तिष्ठन्ति इत्यर्थः अतः इदं महदाश्चर्यं भवति इत्युक्तं तृतीयश्लोके चतुर्थश्लोके अवतारिकां कथयन्ति भाष्यकाराः शृणु तावत् प्राप्यभूतस्य मम अचिन्त्य महिमानम् इदानीं मया स्पष्टम् उच्यते इति भगवान् अभिप्रयति एतावत् पर्यन्तम् एकः विषयः मया प्रतिपादितः इदानीं वक्ष्यमाणं विषयं सम्यक्तया शृणु इति अर्जुनं प्रति कथयति भगवान् शृणु तावत् प्राप्यभूतस्य मम अचिन्त्य महिमानं प्राप्यस्य ब्रह्मणो रूपम् इति तस्मिन् दिनेपि उक्तवान् अहम् अर्थपञ्चकम् इति द्वैते प्रतिपाद्यते तदा अतः प्राप्यस्य ब्रह्मणो रूपम् इत्युक्तम् अतः प्राप्यभूतः सः स एव प्रापकः स एव प्राप्यः इत्यपि प्रतिपादितम् प्राप्यभूतस्य तस्य अचिन्त्य महिमानम् अस्माभिः चिन्तयितुमपि न शक्यते तस्य महिमानं कीदृशम् अस्ति इति महिमानमेव खलु कथयति अस्मिन् अध्याये भगवान् अतः इदं च महिमानम् अस्माभिः चिन्तयितुं न शक्यते तथा भवति महिमानम् इत्युच्यते
मया तथमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेष्वस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः मया ततमिदं सर्वं जगदव्यक्तमूर्तिना मत्स्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्स्थानि भूतानि पश्य मे योगमैश्वरम् भूतभृन्न च भूतस्थः ममात्मा भूतभावनः इति। इदं सर्वं जगत् परिदृश्यमानं चेतना चेतनात्मकं जगत् इत्यर्थः। अव्यक्तमूर्तेन अव्यक्त जगदव्यक्तमूर्तिना अव्यक्तमूर्तिना मया अव्यक्तमूर्तिना नाम स्वरूपम् एतावत् पर्यन्तं न बहिर्व्याप्तमस्ति तदेव अव्यक्तम् इत्युच्यते। एतावत् पर्यन्तं बहिर् न व्याप्तमस्ति अस्य स्वरूपम्। तादृश स्वरूपस्य अस्य स्वरूपयुक्तस्य अस्य भगवतः सः कीदृशः वर्तते? सर्वान्तरात्मा अस्ति। सर्वेषाम् अन्तर्यामित्वेन वर्तते सः भगवान्। तथा युक्तस्य तथा विद्यमानस्य अस्य भगवतः मया इत्यस्ति खलु। तादृशः मया तथम् इदं तावत् व्याप्यभूतमस्ति। कथं? पूर्वं सूक्ष्मतया आसीत्, इदानीं स्थूलतया भवन्ति सर्वेपि पदार्थाः। पूर्वं कथमासीत्? भगवती सूक्ष्मतया इमे पदार्थाः तत्रैव आसन्। नामरूप विभागात् प्राक् तत्रैव आसन् इमे पदार्थाः। इदानीं नामरूप विभागं करोति अयं परमात्मा। अनेन जीवेन आत्मनानुप्रविश्य नामरूपे व्याकरवाणी इति प्रतिपादितम् अस्ति तत्र छान्दोग्योपनिषदि। तथा इदं सर्वं व्याप्तमस्ति भगवता। सर्वभूतानि मत्स्थानान्येव। सर्वाण्यपि भूतानि यतो वा इमानि भूतानि जायन्ते इत्युक्तम्। सर्वाण्यपि भूतानि अन्तर्यामित्वेन विद्यमाने मयि सर्वेपि वर्तन्ते। अहं तेषु न च अवस्थितः। परं तेषु पदार्थेषु अहं नास्मि। सर्वेपि पदार्थाः मयि वर्तन्ते, परं तेषु पदार्थेषु अहं नास्मि, न अवस्थितः। भूतानि मत्स्थानि न च ऐश्वरं मे योगमस्ति। मत्स्थानि भूतानि मत्स्थानि सर्वभूतानि मत्स्थानि न चाहं तेषु अवस्थितः। भूतानि सर्वाण्यपि भूतानि मत्स्थानि सर्वं मम सविधे न वर्तन्ते। सर्वाण्यपि भूतानि यत् मम संकल्पपूर्वकं ध्रियते मया तत्तु मम सविधे वर्तते। ऐश्वरं सः ईश्वरः, ईश्वरस्य भावः, सः ईश्वरः खलु। सर्वस्यापि नियन्तृत्वं तस्य वर्तते। सर्वनियन्ता इत्यतः तस्य संकल्पः मे योगः। योगशब्दस्य अत्र संकल्पः इत्यर्थः। पश्य, मम संकल्पं पश्य, कीदृशम् अहं संकल्पं करोमि इति पश्य। भूतभृत् सर्वेषां
भूतानां धारकः अहमेव भवामि। भूतस्थ न च। भूतानि मां न ध्रियन्ते, मया भूतानि ध्रियन्ते। भूतानि मां न धरन्ति, मया भूतानि ध्रियन्ते इति मम आत्मा एव। मम संकल्पः एव सर्वमपि। मम संकल्पेन एव खलु सर्वमपि लोके जीवन्ति। एकः श्लोकः वर्तते, विना त्वत्संकल्पात् वृषगिरीश अनुरपि न चलते इत्यस्ति। अनुरपि न चलति। विना त्वत्संकल्पात्, भगवतः संकल्पं विना किमपि न चलति। तदेव उच्यते मम आत्मा एव सर्वमपि तस्य संकल्पाधीनम् एव। संकल्पायत्तं सर्वमपि वस्तु। भूतभावनः, भूतस्य कारणभूतः अयमस्ति। कथमस्ति? कारणत्वेन, धारकत्वेन, नियन्तृत्वेन च अयं भगवान् सर्वदा वर्तते। इदमेव भगवतः माहात्म्यं वर्तते। इदं चेतनाचेतनात्मकं कृष्णं जगत्, भाष्यकारस्य पंक्तिः। इदं शब्दस्य परिदृश्यमानं चेतनाचेतनात्मकं जगत् इत्यर्थः। चेतनाचेतनात्मकं कृष्णं जगत् अव्यक्तमूर्तिना, अव्यक्तमूर्तिना नाम अप्रकाशित स्वरूपेण इत्यर्थः। प्रकाशित स्वरूपं यदस्ति तद् व्यक्तमस्ति, अप्रकाशित स्वरूपं यदस्ति तद् अव्यक्तमस्ति। अतः अप्रकाशित स्वरूपेण मया इत्युक्तौ अन्तर्यामिना इत्यर्थः। अन्तर्यामिना भगवता ततं कथं ततं अस्य जगतः धारणार्थं नियमनार्थं च शेषित्वेन व्याप्तम् इत्यर्थः। अस्य जगतः कार्यमपेक्षते खलु। अस्य जगतः कार्यत्वं कदा सम्भवति? भगवान् कारणभूतः। अयं सृष्टिं करोति, संकल्पपूर्वकं सृष्टिं करोति। सृष्टि अनुगुणमेव एतस्य जगतः कार्यं तु चलति इत्येव खलु वेदवाक्यस्य अर्थः। सदैव सौम्य इदमग्रासीत् एकमेवाद्वितीयं तदैक्षत बहुस्यां प्रजायेय तत्तेजो असृजत इत्यस्ति वाक्यं। तदैक्षत, ब्रह्म ऐक्षत इत्यर्थः। संकल्पं कृतवान् परमात्मा इत्यर्थः। किमर्थं संकल्पं कृतवान्? संकल्पं कृत्वा सृष्टिं कृतवान्। सृष्टिः किमर्थं कृता तेन? इदं च जगत् धारणार्थं नियमनार्थं च शेषित्वेन व्याप्तम् इत्यर्थः। सः शेषी भवति, सः धारकः भवति, नियन्ता भवति। सर्वनियन्तृत्वं, सर्वस्यापि पदार्थस्य धारकत्वं, सर्वशेषित्वम् इति इमे गुणाः भगवतः सम्भवन्त्येव। एतेषां गुणानां सम्भवात् एवं व्याप्तम् इत्यर्थः। भगवता एवं व्याप्तम्। यथा अंतर्यामी ब्राह्मणे सर्वान्तर्यामित्वम् अंतर्यामी ब्राह्मणे प्रतिपादितमस्ति। य पृथिव्यां तिष्ठन् यं पृथिवी न वेद, य आत्मनि तिष्ठन् यम आत्मा न वेद इति। य पृथिव्यां तिष्ठन्, या पृथिव्यां तिष्ठति, मंत्रः इतोपि अस्ति। यः पृथिव्यां तिष्ठति यस्य तिष्ठन् यस्य पृथिवी शरीरम् इत्यादिकम् अस्ति। यं पृथिवी न वेद, भगवान् आत्मा भवति, पृथिवी तु शरीरं भवति इति शरीरात्मभाव संबंधः ज्ञेयः वर्तते। शरीरात्मभाव संबंधं विना जगद्ब्रह्मणोः कार्यकारण योगः, कार्य अनन्यत्वं, जगद्ब्रह्मणोः अनन्यत्वं न संभवति।
कार्यकारणयोगः न भवति इत्यतः यः पृथिव्यां तिष्ठन् यं पृथिवी न वेद यः आत्मनि तिष्ठन् यस्य आत्मा शरीरं यम् आत्मा न वेद इति चेतनाचेतन वस्तु जातैः अदृष्टेन अंतर्यामिना इदानीं चेतनाचेतन पदार्थाः लोके वर्तन्ते अदृष्टेन अंतर्यामिना तत्र तत्र व्याप्तिः उक्ता अंतर्यामी अंतर्यामिनं वेदांत श्रवणेन मया ज्ञायते अहं जानामि वेदांत श्रवणात् प्राक् अंतर्यामी कथं ज्ञायते मया इदानीं मम गृहे वर्तन्ते केचन तेषां तावत् वेदांत ज्ञानं नास्ति संस्कृत ज्ञानम् अस्ति वेदांत ज्ञानं नास्ति चेत् अंतर्यामित्वेन भगवान् अस्ति अस्माकं शरीरे इति कथं ते जानन्त्येव कथं ते जानन्ति यद्यपि तेषां संस्कृत ज्ञानं सम्यक् वर्तते तथापि वेदांत श्रवणात् भावात् इदं ज्ञानं नैव आयाति तदेव उक्तं चेतनाचेतन वस्तु जातैः अदृष्टेन अंतर्यामिना तत्र तत्र व्याप्तिः उक्ता अंतर्बहिश्च तत्सर्वं व्याप्य नारायण स्थितः इत्यस्ति ततः मत्स्थानि सर्वभूतानि सर्वाण्यपि भूतानि मयि अंतर्यामिनि स्थितानि मत्स्थानि सर्वाणि भूतानि सर्वाण्यपि भूतानि मत्स्थानादेव उत्पद्यन्ते एवमेव सर्वाण्यपि भूतानि मयि अंतर्यामिनि स्थितानि सर्वेषां भूतानां अंतरात्मत्वेन अहमस्मि मां त्यक्त्वा कश्चिदपि भूतः किंचिदपि भूतं मां त्यक्त्वा नैव गच्छति सर्वेपि पदार्थाः मम सविधे एव वर्तन्ते सर्वेषां पदार्थानां अंतर्यामित्वेन अहमस्मि इति भगवान् वदति तत्रैव ब्राह्मणे अंतर्यामी ब्राह्मणे यस्य पृथिवी शरीरं यं पृथिवीम् अन्तरो यमयति यस्य आत्मा शरीरं य आत्मानम् अन्तरो यमयति इति शरीरत्वेन नियाम्यत्वेन प्रतिपादनात् शरीरात्मभाव संबंधः प्रतिपादितः कुत्र प्रतिपादितः तत्रैव प्रतिपादितः अंतर्यामी ब्राह्मणे एव प्रतिपादितः अतः शरीरत्वेन नियाम्यत्व प्रतिपादनात् सर्वनियन्त्रित्वमपि उक्तं शरीरात्मभाव संबंधः यथा तत्र प्रतिपादितः तथैव यः पृथिवीम् अन्तरो यमयति इति सर्वनियन्त्रित्वमपि प्रतिपादितम् अतः नियन्त्रित्वमपि प्रतिपाद्य शरीरत्वेन नियाम्यत्व प्रतिपादनात् तदा यत्ते स्थिति नियमने प्रतिपादिते शेषित्वञ्च अत्र उक्तमस्ति न चाहं तेषु अवस्थितः भगवान् सर्वस्यापि पदार्थस्य अंतर्यामित्वेन वर्तते परं तेषु भगवान् न तिष्ठति कथं ते न चाहं तेषु अवस्थितः अहं तु न तदायत्तस्थितिः अहं तु न तदायत्तस्थितिः मत्स्थितौ तैः न कश्चित् उपकारः इत्यर्थः तेषाम् उपकारः मया क्रियते परं मम उपकारार्थं ते न भवन्ति माम् उपकर्तुं ते न भवन्ति मम उपकाराय ते तिष्ठन्ति वा पदार्थाः इत्युक्तौ नैव तिष्ठन्ति परं तेषां सर्वेषां पदार्थानाम् उपकारम् अहं करोमि इत्यर्थः न च मत्स्थानि भूतानि न घटादीनां जलाधेरिव मम धारकत्वम् अत्र एकः विषयः ज्ञातव्यः जलादिषु अहमस्मि सर्वभूतेषु अहमस्मि खलु पृथिव्याम् अहमस्मि पृथ्वी विकारेषु नास्मि अहं मत्स्थानि भूतानि घटादीनां जलाधेरिव मम धारकत्वम् पृथ्वी विकार भूतेषु पदार्थेषु मम धारकत्वं नास्ति धारकत्वं तावत् पृथिव्यां वर्तते परं पृथिव्याः धारकत्वं मयि वर्तते
कथं मत्सङ्कल्पेन मया एव तथा सङ्कल्पः कृतः मत्सङ्कल्पेनैव पश्य मे योगम पश्य मे ऐश्वर्यं योगम् इति अन्यत्र कुत्रचित् असम्भावनीयं असाधारण आश्चर्यं योगं पश्य अन्येन कर्तुं शक्यते वा एतादृशः योगः इत्युक्तौ नैव कर्तुं शक्यते मां विहाय अन्यत्र कुत्रापि भवता ईदृशः योगः नैव अनुभवितुं शक्यः अस्य अनुभवः कुत्र भवति भवताम् इत्युक्तौ मयि एव वर्तते कोऽसौ योगः तादृशः योगः कः इत्युक्तौ भूतभृच्च भूतस्थः ममात्मा भूतभावनः भूतभृन्न च भूतस्थः ममात्मा भूतभावनः सर्वेषां भूतानां भर्ता अहं सर्वमपि धरामि सर्वमपि वस्तु अहं धरामि न च तैः कश्चिदपि मम उपकारः तैः एकः अपि उपकारः मया नानुभूयते ते तिष्ठन्त्येव मया सृष्टिः क्रियते मत्सङ्कल्पादेव तेषां स्थितिर्भवति परं तैः मम साहाय्यमेव नास्ति किमपि साहाय्यं नास्ति न तिष्ठति तावदेव ममात्मैव भूतभावनः मम मनोमयः सङ्कल्पः एव भूतानां भावयिता धारयिता नियन्ता च अन्यत् किमपि नास्ति अत्र इति चतुर्थ पञ्चम श्लोकः प्रतिपादितः एतावता अलमद्य श्वः पश्यामः सायङ्काले 6:00 पश्यामः श्वः सायङ्काले एवम् अनेन अलम् अद्य धन्यवादः धन्यवादः